अधारिद्धाश्रियं श्रीमद्वेदवदं सद्विचिरेतेः कारुण्यदीक्षाक्षतं सेवे नन्दधीरभासावसं नारायणं लोकिनं वेदान्तदेशिकेतीन्द्रकटाक्षभक्तत्रयं प्रसारमनस्तगुणमदात्म्यं नारायणाद्यदिव्यकृपाभिषिक्तं श्रीरङ्गनाथविजयः स्वामी வந்து 40ஆம் டைட்டில் சொன்னாலே போதும் करुणेन च रक्तभूतं शेषाचले शुचिरभूतित शास्त्रवृद्धं श्रीशेषाद्रिवात्सगुरुवर्यमहं भजामि। द्वितीयाध्याये चतुर्थे पादे षष्ठमधिकरणं ज्योतिरादिष्टानाधिकरणं सूत्रद्वयमिदमधिकरणं ज्योतिरादिष्टानं तु तदा वर्णात् प्राणवता शब्दात् तस्य च नित्यत्वात् इति। तत्र संगतिः पूर्वं पंचभिः अधिकरणैः इंद्रियादीनां पंचवृत्तिप्राणस्य च आत्मनः उत्पत्ति संख्या परिमाणं च निरूपितम्। श्रुतिषु अज्ञायदेवतानाम् इन्द्रियादिदृष्टातृत्वम् अवगम्यते, तथा अनुभवेन जीवस्यापि इन्द्रियादिदृष्टातृत्वं श्रूयते। देवतानां जीवात्मनस्य इन्द्रियादिदृष्टानं स्वायत्तं न तु परमात्मायत्तम् इत्याशंका परिहारार्थम् इदमधिकरणम् आरभ्यते। तत्र संशयः ज्योतिरादीनाम् अग्न्यादि ज्योतिरादीनां वागादिष्ठा देवतानाम् अग्न्यादीनां वागादिष्ठानं स्वायत्तम् उत परमात्मायत्तं तदर्थं नैरपेक्षप्रतीतेः समीचीना उत भ्रान्तिमूला इति संशयः। तत्र पूर्वपक्षः नैरपेक्षप्रतीतेः देवतानाम् इन्द्रियाद्यधिष्ठानं स्वायत्तमेव परमात्मा संकल्पायत्तम् इति पूर्वपक्षः। अत्र सिद्धान्तः ज्योतिरादधिष्ठानं तु अग्नि प्राणः मुखं प्राप्यते ज्योतिरादिष्टानं तु तदा वर्णात् प्राणवता शब्दात् तस्य च नित्यत्वात्। तत्र सिद्धान्तः अनेन सूत्रेण उच्यते। ज्योतिरादीनाम् अग्न्यादीनां प्राणवता सह जीवेन सह श्रूयमानम् अधिष्ठानम् इन्द्रियादिप्रवर्तनं तदा वर्णात् तस्य परमात्मनः आवर्णात् संकल्पादेव प्रयुक्तं भवति, न तु स्वायत्तम् इत्यर्थः। कुतः संकल्पादेव प्रयुक्तं भवति? कुत इति चेत् शब्दात् ज्योतिरादीनां देवतानां जीवात्मनस्य इन्द्रियादधिष्ठानस्य परमात्मायत्वश्रुतेः अन्तर्यामि ब्राह्मणे योग्नौ तिष्ठन् इत्यादि वाक्यैः परमात्मा नियाम्यत्वं श्रूयते। किञ्च अज्ञादेवतानां परमपुरुष आज्ञया अनुवर्तित्वं भीषाश्वात्पादः पवते इत्यादिभिः श्रूयते। तस्य च नित्यत्वात् चकारः इयतु समुच्चार्थः। अनेन सूत्रेण देवतानाम् इन्द्रियादधिष्ठानस्य स्वरूपानुबन्धित्वेन नित्यत्वं प्रदर्श्य परमात्मा अधीनत्वं स्थाप्यते। सूत्रार्थश्च तस्य इन्द्रियाणां परमात्मा अधिष्ठितत्वस्य नित्यत्वात् नियतत्वात् हेतोः च तत् यतः तत् सृष्ट्वा इत्यादि सर्वेषु चिदचित् वस्तुषु नियमनार्थम् परमात्मनः अनुप्रवेशः स्वरूपानुबन्धितया नियतः इति श्रूयते। एवं भगवद्गीतासु
अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्यागमिदं कृष्णम् एकांस्तेन स्थितो जगत् इदं कृष्णं जगत् चेतना चेतनात्मकं सर्वम् अहम् अन्तर्यामितया सहस्रेषु अन्यतमेन अंशेन स्थित्वा प्रवर्तयामि. इदं एकांशेन स्थितो जगत् शरीर